अहं प्रथमं भवान् समीपे प्रेषणीयं वा? एकवारं भवान् दृष्ट्वा अद अनन्तरं अस्तु तथा करोतु, चिन्ता अस्तु, तथा करोतु, चिन्ता नास्ति। अस्तु महोदय, अस्तु। अद्य यावत् पर्यन्तं कापि शंका अस्ति वा? सपना महोदय, सरस्वती महोदय, जयप्रदा महोदय, कार्तिक महोदय, कर्मणि कर्मणि मध्ये वा, तव्यतनियर् प्रत्यये वा, त प्रत्यये, कापि शंका अस्ति वा? इदानीं नास्ति। इदानीं पृथक् पृथक् पश्यामः चेत् सन्देहः न भवति, किन्तु सर्वं मिलित्वा हृदे स्थापयित्वा चिन्तनं कुर्मः चेत् बहु क्लेशः भवति। आम्, सर्वम् एकस्मिन् एव समये, खलु? तथा वदति वा? तर्हि अस्तु, तर्हि नाम तस्य अवधि इत्युक्ते सप्ताहद्वयं वा सप्ताहत्रयं ददातु, चिन्ता नास्ति। नाम क्त प्रत्ययस्य कृते सप्ताहत्रयं, लोट्लकारस्य कृते सप्ताहद्वयं, तर्हि अवकाशः अस्ति चेत् ते नाम मन्दगतया करिष्यन्ति सर्वे। गृहपाठस्य विषये न उक्तवती महोदय, प्रवेशपुस्तके पाठ्यविषय तस्मिन् विषये उक्तवती। ओ, तस्मिन् विषये किं किं, पुनः एकवारं वदतु। तर्हि प्रवेश पाठ्यक्रमे किं भवति? परिचयपुस्तके। ओ, परिचयपुस्तक प्राप्त, पुस्तकं प्राप्तं वा? पुस्तकं न प्राप्तवती महोदय, अहं प्रिण्टौट् स्वीकृतवती। ओ, एवं वा? ओहो, तर्हि आवश्यकम् इति मन्ये महोदय। किं गृहकार्यम् अत्यावश्यकम्? गृहकार्यम् अत्यावश्यकम्? अहं जानामि, अहं न इच्छामि किम्। इन्दिरा महोदय, पुनः एकवारं वदतु, अहं सम्यक् न अवगतवान्। न महोदय, गृहपाठस्य विषये अहं न उक्तवती, सम्पूर्णपरिचयपुस्तके यान् पाठ्यविषयान् ये पाठ्यविषयाः तत्र सन्ति सर्वं मनसि स्थापयित्वा चिन्तनं कुर्मः चेत् बहु क्लेशः भवति। एकमेकं पाठं स्वीकृत्वा अनन्तरं वयं तत्र किम् अस्ति इति चिन्तयामः, तत्र चिन्तनं सम्यक् अस्ति, सर्वं मिलित्वा चिन्तयामः चेत् तत्र किम् अस्ति अत्र किम् अस्ति इति क्लेशः भवति, क्लेशः भवति। अस्तु, तर्हि पृथक् पृथक् स्वीकरणीयं, खलु? नाम इत्युक्ते प्रथमम् एकं विषयं स्वीकृत्य तस्य अध्ययनं कृत्वा तस्य गृहपाठं कृत्वा अग्रे गच्छामः इति अस्ति वा भवत्याः आशयः? आं महोदय, अत्र परीक्षायाः कृते, परीक्षायाः कृते सुलभं भवति यदा वयं कुर्मः तस्मिन् समये किञ्चित् क्लेशः भवति। आम् आम्, सत्यं सत्यं। तर्हि वैयक्तिकविचारः आम् अभ्यासमेव, पुनः पुनः अभ्यासं करणीयम्। अस्तु, पुनः पुनः अभ्यासः। वैयक्तिकविचारः अस्ति, गृहकार्यम् अनावश्यकम्। तत्र किञ्चित् अभ्यासम् अधिकं कर्तुम् अस्ति चेत् सम्यक् भविष्यति इति मन्ये। परञ्च अत्र विचारः अस्ति यत् गृहकार्यम् एव अभ्यासः भवति, नाम गृहकार्येण एव अभ्यासः भवति इति कश्चन विचारः। कार्येण एव अभ्यासः भविष्यति वा? अस्तु, इति चिन्तनम् अस्ति। अतः अन्य कोऽपि किम्, एनी अदर् मोड् आफ् डूयिङ्ग् अभ्यास इस् अ बेटर् वे, बिकास् लेट् मी गिव् सम् पर्सनल् एक्साम्पल्। When we say grahakaryam, it becomes a sort of a assignment, burden, oh, we have to do this time bound, this one.
that is not the right way of learning. Manasi eva agachati chet vayam sikishyamaha vayam utsahena sikishyamaha utsahat bhavati bhavitum arhasi chet tada tatra bahu antrika vicharaha krutavantaha manana bhavishyati tatra tadapi yogyam parancha गृहकार्येण किञ्चित् सुलभं भवति इति चिन्तनमपि अस्ति तेन नाम तम् एकं मार्गम् अस्ति एक एव मार्गः अस्ति इति नास्ति तम् एक कार्तिक् महोदय फर् पीपल् लैक् मी अट्लीस्ट् फर् मी if there is homework, at least I put that effort to go through the lesson and then read. Otherwise, other priorities take over at home. Okay, cooking and other cleaning take over priority than study. This day I will say, okay, I have homework. I have to submit this. So I will stretch myself. And the same way, at least Gruhapatham will actually force me to, okay, I have to read this lesson and do this homework. It is not that we are not self-motivated, but priority. Vayaktika vichara eva. Astu adhya atra. Prathamam etam subhashitam etat subhashitam svikurmaha. कः वदति स्वप्ना महोदय भवती आरम्भं करोतु पद्माकरं दिनकरो विकचिकरोति चन्द्रो विकसयति कैरवचक्रवालं नाभ्यर्थितो जलधरोऽपि जलं ददाति सन्तः स्वयं परहिते निहिताभियोगाः प्रथमं पंक्तिं स्वीकरोतु पद्माकरं दिनकरो पद्माकरं दिनकरः विकचिकरोति अस्मिन् पाठे अस्ति महोदय हां महोदय पाठे नास्ति तत् सुभाषितम् अस्ति पाठे अत्र एकः पञ्चमः पाठः पञ्चमे पाठे अस्ति पञ्चमे पाठे प्रथमं पंक्तिं स्वीकरोतु पद्माकरं दिनकरो विकचिकरोति अत्र कर्ता कः अस्ति स्वप्ना महोदय दिनकरः किं करोति विकचिकरोति दिनकरः कम विकचिकरोति पद्माकरं विकचिकरोति विकचिकरोति इत्युक्ते किं करोति विकासयति दिनकरः इत्युक्ते किं सूर्यः दिनकरः इत्युक्ते किं सूर्यः पद्माकरम् इत्युक्ते किम् पुष्पं कमलम् पद्माकरं विकचिकरोति दिनकरः पद्माकरं विकचिकरोति स्पष्टमस्ति वा स्वप्ना महोदय सरस्वती महोदय द्वितीयं पङ्क्तिं स्वीकरोतु पद्मं इत्युक्ते कमलं पद्माकरम् अपि लोटस् पद्माकरं वस्तुतः तत्र पद्माकरस्य नाम पद्मानां सरोवरः इति अस्ति तस्य संज्ञा परञ्च अत्र कमलम् इति स्वीकरोतु सूर्यः कमलं विकचिकरोति विकासयति सरस्वती महोदय द्वितीयं वाक्यं स्वीकरोतु चन्द्रो विकासयति कैरव चक्रवालम् चन्द्रः
कर्तापदं कर्तृपदं चंद्रः विकासयति विकासयति क्रियापदं विकासयति के कर कैरव चक्रवालम कैरव चक्रवालम कैर कैरव चक्रवालम कैरव चक्रवाल चक्र वालम विकासयति चंद्रः कम विकस विकासयति कैरव कैरव चक्रवालम कैरव चक्रवालम इत्युक्ते किम् नाम श्वेतवर्णानां श्वेत श्वेतवर्ण श्वेतवर्णानां कमलानां श्वेतवर्ण कमलम कैरव चक्रम तर्हि सूर्यः पद्माकर वदन्ति तस्य किम् ब्रह्मकमल इति वदन्ति मन्ये ब्रह्मकमलः ब्रह्मकमल इति रात्रि दशवादन पर्यन्त विकसति आम् तर्हि सूर्यः विकचि करोति नाम दिने विकचि करोति चन्द्रः कैरव चक्रवालं विकासयति इत्युक्ते रात्रौ करोति अग्रे कस्य क्रमः अस्ति तृतीयः षड् अधुना हा इन्द्रा महोदय भवति नाभ्यर्थितो जलधरोऽपि जलं ददाति न अभ्यर्थितः जलधरः अपि जलं ददाति अभ्यर्थितः जलधरः अपि जलं ददाति जलधरः इत्युक्ते किम् यः जलं धरति जलं कः धरति जलं ददाति जलधरः मेघः मेघः जलधरः इत्युक्ते मेघः प्रार्थनया विना अपि मेघः जलं ददाति मेघः जलं ददाति मेघः प्रार्थना विना प्रार्थनया विना जलं ददाति कार्तिक महोदय सन्तः स्वयं परिहिते निहिताभियोगाः निहिताभियोगाः सन्तः इत्युक्ते सज्जनाः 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 स्वयं यदि वयम् आशय विना आशयेन स्वयं परि अस्माकं समस्याः परिहरन्ति परिहरन्ते परिहिते परहित पर इत्युक्ते अन्यस्मिन् परहिते अन्यस्य अन्यस्य हितः परहितः हितं करो हितं कुर्वन्ति अन्यस्य पर अन्यस्य हितं चिन्तयति अन्यस्य हितं करोति सन्तः स्वयं परहिते निहिताभियोगा निहिताभियोगा इत्युक्ते निहिताभियोगा इत्युक्ते विना इन्वॉल्व देमसेल्व्स इन्वॉल्व इन दैट हां निहिताभियोगा निहिताभियोगा इत्युक्ते नाम अन्ये अन्येषां हिते ते स्वयं तत्र किं वदामः कार्यं कुर्वन्ति ते सर्वे सज्जनाः प्रयासं कुर्वन्ति अत्र एकः शब्दः अस्ति अवगाहनं कार्यं करिष्यन्ति अत्र एकः शब्दमस्ति अवगाहनम् अवगाहनम् इत्युक्ते इस् टु इमर्स वन सेल्फ इन टू इट अवगाहनम् इति अस्ति एकः शब्दः तर्हि कार्तिक महोदय शुभाषितकारस्य आशयः कः अस्ति अत्र आशयः अस्ति संतजनस्य उपकारं कदा कथं भविष्यति इति उक्तवन्तः तत्र कंपैरिजन त्रीणि उदाहरणानि दत्वा कंपैरिजन कृतवान्
हाँ परंच तत्र प्रथमं किम् अस्ति प्रथमः उदाहर प्रथमं उदाहरणं दिनाकर दिनाकरस्य उदाहरणं नाम तत्र दिनाकरः तत्र प्रार्थना अपेक्षते वा सूर्य सूर्यस्य कृते प्रार्थना अपेक्षते वा कृपया विकचीकरोतु इति अस्ति वा न स्वयमेव करोति प्रार्थनया विना पद्माकरः नाम दिनाकरः पद्माकरं विकचीकरोति सत्यं खलु तथैव किम् अस्ति चन्द्रः ब्रह्मकमलं विकसति विकासयति तत्रापि प्रार्थना नास्ति तत्र कापि नाम प्रार्थना नास्ति उत्तमं अग्रे अग्रे मेघः जलं ददाति जलधरः अपि मेघः जल नाम मेघः अपि जलं ददाति तथैव न अपेक्षयति सम्यक् तथैव सज्जनाः किं कुर्वन्ति सज्जनाः अपि प्रार्थना न अपेक्षय सम्यक् सर्वं अन्यजनानां हितः चिन्तयति कार्यं करोति कार्यं कुर्वन्ति अन्येषां कार्यं कुर्वन्ति इति आशयः अस्ति इतोपि एकमस्ति तत् स्वीकुरु आरम्भन्ते महोदय एकः प्रश्नः अस्ति विकचीकरोति विकसयति डिफरेंस डिफरेंस नास्ति महोदय समानार्थ समानः अर्थः महोदय भवान् यदि एक्स टाइप करोति चेत् तत्र दट एस एस दट बिकम्स राइट अवग्रहचिह्नं भविष्यति आम् एक्स एक्स एव आम् एक्स नास्ति वा अस्तु स्मॉल एक्स वा आम् ओ तत्र क्ष इति आगतः आरम्भते मे वाज्ञः हा कस्य क्रमः अस्ति कृपया पठतु अग्रे कस्य क्रमः अस्ति गीता महोदय इति चिन्तयामि गीता महोदय कृपया स्वीकरोतु अहं पठामि महोदय आरभन्ते मे वाग्नः कामं व्यग्रा भवन्ति च महारम्भाः कृतधियः तिष्ठन्ति च नराकुला आरभन्ते अल्पम् एव आज्ञाः अल्पम् एव आज्ञाः अज्ञाः अज्ञाः कामं किं करोतु गीता महोदय आरभन्ते अल्पम् एव अज्ञाः क्षम्यतां महोदय न श्रूयते महोदय पुनः एकवारं वदतु क्षम्यतां कीड्स् फर् डिस्टर्बिङ्ग् अस्तु क्षम्यतां कामं शाल कण्टिन्यू प्लीज् कण्टिन्यू प्लीज् कण्टिन्यू कामं व्याघ्राः
भवन्ति च अत्र पूर्ण पुनः एकवारं योजयामः अज्ञाः आरभन्ते अज्ञाः आरभन्ते अज्ञाः किम् आरभन्ते अल्पम् आरभन्ते अल्पम् अज्ञाः अल्पम् एव आरभन्ते अज्ञाः इत्युक्ते किं गीता महोदय I mean, like, can we say Gnatavantaha? I don't know. I'm not getting the exact English word. Jnaha. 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 That is. Yaha janati sahad jnaha. Yeah, Gnatavantaha, I said. I mean, like, yeah, Gnatavantaha only I said. I mean, like. Yaha janati sahad jnaha. Huh. अज्ञः इत्युक्ते किम् अज्ञः यः न जानाति यः किमपि न जानाति अवगच्छति वा गीता महोदय आम् महोदय शास्त्रज्ञः इत्युक्ते किम् यः शास्त्रं जानाति शास्त्रज्ञः सः शास्त्रज्ञः तन्त्रज्ञः इत्युक्ते किम् यः तन्त्रं जानाति या तान्त्रिक सः तन्त्रज्ञः सः तन्त्रज्ञः विशेषज्ञः इत्युक्ते किम् यः किमपि विशेषं जानाति सः विशेषज्ञः शास्त्रज्ञः शास्त्रज्ञः विशेषज्ञः तन्त्रज्ञः तथैव अज्ञः अज्ञः इत्युक्ते यः किमपि न जानाति तर्हि अज्ञाः अत्र बहुवचने अस्ति अज्ञाः आरभन्ते अज्ञाः अल्पम् एव आरभन्ते यदा अज्ञाः अल्पम् एव आरभन्ते तदा ते कथं भवन्ति यदा यदा अज्ञाः अल्पम् एव आरभन्ते तदा तदा ते भवन्ति तदा ते भवन्ति तदा ते कथं भवन्ति तदा ते कामं तदा ते कथं भवन्ति अत्र प्रायशः मम पक्षतः एव समस्या अस्ति जालपुटस्य श्रूयते वा आम् महोदय आम् महोदय अस्तु तदा ते कामं व्यग्रा भवन्ति व्यग्रा इत्युक्ते किं व्यस्तः चिन्ताकुलः व्यग्रः इत्युक्ते व्यस्तः वस्तुतः तर्हि यदा अज्ञः अल्पमेव आरभन्ते तदा ते कामं व्यग्राः भवन्ति कामं व्यग्राः भवन्ति किमर्थं कामं इति अस्ति अत्र महोदय व्यग्राः भवन्ति अवगच्छामि परन्तु कामं व्यग्राः इत्युक्ते कामम् इत्युक्ते मम आशयः अस्ति तस्मिन् कार्ये कामं व्यग्राः भवन्ति नाम तत्र आङ्ग्लभाषायां वदामः खलु डिज़ायर्स् इति मन्ये महोदय पुरुषार्थविषयात् भविष्यति इति मन्ये कामम् इच्छा कामयति whatever they start they are more inclined to that and they feel more involved in that कामं व्यग्राः भवन्ति out of a desire to get something they get into the action yeah yeah
अत्र चिन्ताग्रस्ताः भवन्ति इति अपि आशयः अस्ति खलु व्यग्राः कामं महोदय डज इट मीन दैट दे द पीपल हु आर फूलिश और नो नॉट वाइज पीपल दे स्टार्ट विथ स्मॉल थिंग्स अल्पमेव बट दे डोंट हैव इंटरेस्ट टू कंटिन्यू फर्दर दे लूज इंटरेस्ट क्वाइट इजीली नो इन स्पाइट ऑफ स्टार्टिंग स्मॉल थिंग्स they are very worried about it. That is what the meaning is. They are very worried with that small thing. Yeah. Because you see the next line, Maharambaha kruti daya tishtanti cha nirakulaha. Nirakulaha ityukte namatatra kapi chinta nasti. Chinta nasti. Yeah. Chintaya vina te karyam kurvanti. Kurvanti. Parantya kidusham karyam kurvanti. Yeah, big deal. Haan. Big karyam. Maharambaha. Maharambaha. अग्रिमे पंक्ते कथम अस्ति महारम्भः कृतिविधाः अत्र कर्तृपदं किम् अस्ति महारम्भः कृतधीयः कृतधीयः तिष्ठन्ति तिष्ठन्ति निराकुलाः तिष्ठन्ति कीदृशं निराकुलाः तिष्ठन्ति निराकुलाः तिष्ठन्ति निराकुलाः तिष्ठन्ति कृतिधियः निराकुलाः तिष्ठन्ति अत्र वस्तुतः विसर्गः अस्ति निराकुलाः तिष्ठन्ति ते कदा तिष्ठन्ति निराकुलाः महारम्भः नाम ते महाआरम्भाः नाम बृहत् कार्यं यदा ते आरम्भं कुर्वन्ति तथापि यद्यपि ते बृहत् कार्यम् आरम्भं कुर्वन्ति तथापि ते निराकुलाः तिष्ठन्ति के निराकुलाः तिष्ठन्ति कृतधीयः इत्युक्ते किम् अत्र अपोजिट् आफ् अज्ञः कृतधीहि इति शब्दः अस्ति कृतधीहि कार्यं पूर्णतः जानन्ति ये जनाः कार्यं पण्डिताः पण्डिताः विद्वांसः क्षम्यतां विद्वांसः अवगच्छन्ति वा राजश्री महोदय आम् महोदय अवगच्छामि एकवारं पुनः एकवारं अस्मान् कृपया भवती बोधयतु किमस्ति सुभाषितस्य अर्थं किमस्ति इति वदतु आरम्भते अल्पं मे अत्र अहं दर्शयामि कृपया भवती वदतु किञ्चित् अत्र मूढाः अल्पकार्यं आरम्भं कुर्वन्ति तथापि ते चिन्ताकुलः भवन्ति कामव्याघ्रम् इत्युक्ते कामं व्यग्रः इत्युक्ते चिन्ताकुलः भवन्ति कृतधियः इत्युक्ते विद्वांसः न पण्डिताः बृहत् कार्यं आरम्भं करोति चेत् ते तिष्ठन्ति निराकुलः निश्चिन्तया तिष्ठन्ति ते निश्चिन्तया तिष्ठन्ति नाम ते कार्यं तु कुर्वन्ति परञ्च यदा कार्यं कुर्वन्तः सन्ति तदा ते निराकुलाः तिष्ठन्ति निराकुलाः तिष्ठन्ति कार्तिक् महोदय स्पष्टमस्ति वा आम् महोदय अस्तु उत्तमम् अत्र
पाठे कश्चन पदसंग्रह इति नामना भागः अस्ति सर्वेषां समीपे पुस्तकं नास्ति खलु इंदिरा महोदय समीपे नास्ति नास्ति महोदय नास्ति वा अस्तु पुनः एकवारं सुभाषित हां कार्तिक महोदय भवतः समीपे अपि नास्ति वा न महोदय अंतर्जाल मध्ये अस्ति तद् ड्राइव्स मध्ये पुस्तकम् अस्ति चेत् तद् स्वीकृतवान् क्षम्यताम् अहम् अधुना एव लिखामि ह्यः रात्रौ अहं विलम्बेन अत्र गृहम् आगतवान् इति कारणेन मन्दा सुकन्या महोदय भवत्याः समीपे पुस्तकम् अस्ति भवती वदति वा सुभाषितं हा वदामि महोदय हा वदतु वदतु यदा किञ्चित् ज्ञोऽहं किञ्चित् ज्ञोऽहं गज इव मदान्धः समभवम् तदा सर्वज्ञोऽस्मीत्य भवदवलिप्तं मम मनः सर्वज्ञोऽस्मीत्य क्षम्यतां स्मीत्य भवदव लिप्तम् तं मम मनः मम मनः यदा किञ्चित् बुधजन सकाशादवगतम् सकाशात् अवगतम् तदा मूर्खोऽस्मीति ज्वर इव मदो मे व्यपगतः हा अधुना कस्य क्रमः अस्ति राजश्री महोदय भवती स्वीकरोतु यदा किञ्चित् अग्न्यो अहं गज इव मदान्तः समभवम् अत्र पृथक् कुर्मः यदा तु स्पष्टम् अस्ति किञ्चित् यदा किञ्चित् ज्ञः अहं राजश्री महोदय यदा किञ्चित् ज्ञः अहं गज इव मदान्धः समभवम् मदान्धः इत्युक्ते गर्वः दम्भः गर्वः मदान्धः समभवम् समभवम् इत्युक्ते अहं मन्ये सम अधिक अभवम् सम अभवम् अभवम् लङ्लकारस्य समभवम् तर्हि यदा किञ्चित् ज्ञः अहं तर्हि गज इव मदान्धः समभवम् कः समभवम् राजश्री महोदय गज अहं समभवम् यदा किञ्चिदपि ज्ञानम् अस्ति चेत् गज इव
गर्वः मदम् अभवम् अभवत् किञ्चिदपि ज्ञानम् अस्ति चेत् गज इव समभवं गज इव मदम् अभवत् अत्र मदान्धः मदान्धः इत्युक्ते तत्र पुनः विग्रह कर्तुं शक्यते अत्र मदम् अन्धः मद अन्धः अत्र मद अधिक अन्धः इत्युक्ते मदान्धः मदान्धः अत्र शब्दद्वयम् अस्ति मद इत्युक्ते गर्वः गर्वः अन्धः इत्युक्ते अन्धः यः द्रष्टुं न शक्नोति सः अन्धः तर्हि मदान्धः गर्वेन अन्धः अन्य किमपि न अहं चिन्तयामि केवल गर्वेण नाम वर्तनं करोमि तर्हि राजेश्री महोदय कष्टमस्ति वा यदा किञ्चित् ज्ञः अहं तर्हि गज इव मदान्धः समभवम् अग्रिमं वाक्यं स्वीकरोतु द्वितीयं वाक्यं तदा सर्वज्ञोऽस्मि तदा सर्वज्ञः अस्मि हा सर्वज्ञ अस्मि इति अभवद् सर्वज्ञः अस्मि इति अभवद् इति अभवत् अभवत् सर्वज्ञोऽस्मीति अवलिमप्तम् तत्र टङ्कर दोषः अस्ति महोदय अवलिप्तम् म नास्ति तत्र मकार नास्ति अवलिप्तम् क्षम्यताम् सर्वज्ञ अस्मि इति अभवत् अवलिप्तम् मम मनः करोतु विवरणं शक्यमस्ति चेत् राजश्री महोदय तदा यदा किं सर्वज्ञः अस्मि इति अभवत् अवलिप्तं किञ्चिदपि ज्ञानम् अस्ति चेत् गर्वः अभवत् तदा मम मनसि अहं तदा मम मनसि अहं चिन्तयामि अहं सर्वज्ञः अस्मि इति अत्र अस्मिन् वाक्ये कर्ता कः अस्ति महोदय सर्वज्ञः अस्मि मनः अभवत् सत्यं खलु मनः अभवत् मनः कथम् अभवत् अवलिप्तम् अभवत् राजश्री महोदय अवगच्छति वा आम् महोदय अवलिप्तम् इत्युक्ते किं मग्नः मग्नम् अभवत् मनः मग्नम् अभवत् मनः कुत्र मग्नः अभवत् कुत्र मग्नम् अभवत् कस्मिन् भावे मग्नम् अभवत् अहं सर्वज्ञ सर्वज्ञ इति भावे मम मनः अहं सर्वज्ञ अस्मि क्षम्यताम् अहं सर्वज्ञः अस्मि अत्र वस्तुतः सर्वज्ञोऽस्मि इति भवति परन्तु अहं सर्वज्ञ अस्मि
इति भावे मम मनम मम मनः अवलिप्तम अभवत् अवगच्छति वा आम महोदय सर्वेषां कृते अस्ति वा जय जय महोदय भवती अवगच्छति वा अवलिप्तम इति न अवलिप्तम इत्युक्ते मग्नः मम मन तस्मिन् भावे मग्नः अभवत् अवलिप्तम लिप्तः लिप्तम मग्नः अभवत् कदा मग्नः अभवत् अंडरस्टैंड लिप्तम सो हाँ सो माय माइंड वाज कंप्लीटली इमर्स्ड इन दैट लिप्तम immersed in what feeling that I am sarvajna iti bhave manah okay liptasya artha surrounded by iti ha ityukte immersed eva eva khalu surrounded by agre kaha swikaroti swapna mahoday ityukte garvah na va mahoday ha bava liptam गर्वः न वा आप्ते मध्ये प्राउड अरगेंट हॉटी इति अस्ति अवलिप्तः मम मन अवलिप्तम अवलिप्तम इत्युक्ते कुत्र अस्ति हॉटी इत्युक्ते आप्ते आप्ते मध्ये किम् अस्ति लिखितम् प्राउड प्राउड अरगेंट हॉटी इति अस्ति अवलिप्त प्राउड हॉटी तरि कथम अत्र योजयामः मम मनः प्राउड अभवत् हॉटी फिल्ड विथ गर्वम महोदय अहम् सर्वज्ञः अस्मि इति मम मनः अवलिप्तम् अभवत् हाँ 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 तरी मम मनः तत्र गर्व भावः अस्ति खलु गर्व भावः अहम् सर्वज्ञ अस्मि इति गर्व भावः गर्व भावः चिन्तयति चिन्तयाम मनः चिन्तयति मनः चिन्तनं करोति अहम् सर्वज्ञः इति अहम् सर्वज्ञः अस्मि इति अग्रे स्वप्न महोदय भवती स्वीकरोतु तृतीयं पंक्ति यदा किञ्चित् किञ्चित् बुद्धजन सकाशादवगतम् बुद्धजन सकाशात् सकाशात् अवगतम् अवगतम् यदा किञ्चित् किञ्चित् बुद्धजन सकाशात् बुद्ध जन सकाशात् इत्युक्ते किं स्वप्न महोदय बुद्ध जन सकाशात् बुद्ध जन सज्जन बुद्ध जन इत्युक्ते